ज्ञानयोपेतास्ते मे युक्ता तमामथा एत्वक्षरमनिर्देश्य व्यक्तं पर्युपासते सर्वत्र कमचिञ्चय च कूटस्थं अचलं ध्रुवम् सन्नियमेन्द्रियग्रामः सर्वत्र समभूतय प्राप्नुवन्ति मामेव सर्वभूतहिते रतः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसा अव्यक्ताय गतिर्दुःखदेहगतिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परम् अनन्येन योगेन मां उपासते तेषामोच्चमूर्धर्ता मृत्यु संसारसागर भवानचित्तत्पार्थ मय्यावेशितचेतसा मय्येव मन आदस्व मयि बुद्धिनिवेशय नमशिष्यसि मय्येव अत ऊर्ध्व न संशय अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्मं परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथेऽप्यशक्तोऽसि कर्तुमद्युगमाश्रितं सर्वकर्मफलत्यागं ततः कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् ध्यानात्